नमो वाचे याचोदिताया चानुदितादस्सी वाचे नमो नमो वाचे नमो वाचस्पतये भगवता अनुग्रहेण वराहरूपेण उद्धृत भूमण्डलम् तत्र तद्भूमौ एष्याखण्डस्थ पुण्यतमभूमिः भारतदेशः तत्रस्थाः सर्वे वर्णीयाः सम्प्रदायस्थाः कुलधर्मानुसारिणः सनातनधर्मसंरक्षकाः अनुसारिणः सर्वे भाग्यशालिनः इति मन्ये। श्रुतिः श्रुत्या प्रतिपादयति नमो वाचे अस्माभिः उच्यमान एकैक अक्षरमपि परहिताय भवतु इति। न केवलं कालहरणं भवेत् काव्यशास्त्रविनोदेन कालो गच्छति धीमताम् इति वाक्यमस्ति। अतः प्रतिक्षणं प्रतिदिवघण्टां प्रति दिनं भगवतः सेवार्थं दशभिः इन्द्रियैः क्रियमाणकामादिविषयान् त्यक्त्वा प्रतिषेधं कृत्वा दशान् इन्द्रियान् मनसि स्थापयन् मनः हृदि निधाय आत्मविचारं बुद्ध्या कुर्वन् अस्माकं जीवनम् उत्तमोत्तमं कर्तव्यमिति अद्य मे धारणा चिन्तनं। नमः सर्वेभ्यः।